यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषाणः यदन्नेनाधिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि ग्रीष्मयुग्मः शरद्धविः सप्तास्यादन्परिधयः त्रिस्सप्तसमितः कृताः जातमग्रतः तेन देवा अयुजन्त साध्यार्षयश्च ये तस्माज्जज्ञात् सर्वहुतः सम्भृतं बृषदाज्यं पशुगुस्तागुश्चक्रे वाजव्यान् अहरण्यान् ग्राम्याश्च ये तस्माज्जज्ञात् सर्वहुतः रजस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यदस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भयादतः गावो जज्ञिरे तस्माज्जाता अजापयः यत्पुरुषं यददुः चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत तद्भ्यां भूमिर्दिशश्रोत्रादु तदा लोकागुमकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमदस्तु पारे सर्वाणि रूपाणि विचित्य धीरः चक्रः प्रविद्वान् प्रतिष्ठदस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानः सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा अच्छ विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्ताद् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः. అందరికీ శుభోదయం అండి. కొండపావులూరు అనే ఊరిలో దత్తాత్రేయ స్వామి అనఘాదేవికి తైలాభిషేకం జరుగుతుందండి ఈరోజు. తైలాభిషేకం తర్వాత సుగంధ ద్రవ్యాలతో అభిషేకాలు చేశారు. ఆ తర్వాత చక్కటి పుష్పాలతో అలంకారం జరిగింది. ఈ దత్తాత్రేయ స్వామి అనఘాదేవికి చేసిన ఈ అలంకార దర్శనం అందరూ చేసుకోండి. స్వామివారి ఆశీర్వచనములు, అమ్మవారి ఆశీర్వచనములు పొందండి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ మై వీడియో. మీ అందరికీ నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. దత్తాత్రేయ స్వామినే నమః. ఓం శ్రీ దత్తాత్రేయ స్వామినే నమః. ఓం శ్రీ మాత్రే నమః. ఓం శ్రీ మాత్రే నమః.